दशकं 5 व्यक्ताव्यक्तमिदं न किञ्चिदभवत् प्राक्प्राकृतप्रक्षये मायायां गुणसाम्यरुद्धविकृतौ त्वय्यागतायां लयम् नो मृत्युच्च तदामृतं च समभून् नान्हो न रात्रे स्थितिः तत्रैकस्त्वमशिष्यथा किल परा नन्दप्रकाशात्मना कालः कर्म गुणा च जीवनिवः विश्वं च कार्यं विभो चिल्लीलारतिमेयुषि त्वयि तदा निर्लीनता माययुः तेषां नैव वदन्त्यसत्त्वमयि भोः शक्त्यात्मना तिष्ठतां नो चेत् किं गगनप्रसूनसदृशां भूयो भवेत् सम्भवः एवं च द्विपरार्धकालविगता वीक्षांसि सृक्षात्मिकां बिभ्राणे त्वयुचक्षुभे त्रिभुवनी भावाय माया स्वयं मायातः खलु कालशक्तिरखिला दृष्टं स्वभावोऽपि च प्रादुर्भूय गुणान् विकासे विदधुः तस्याः सहायक्रियाम् माया सन्निहितो प्रविष्टवपुषा साक्षीति गीतो भवान् वेदैस्तां प्रतिबिम्बतो विविशिवान् जीवोऽपि नैवापरः कालादिप्रतिबोधिताथ भवता सञ्चोदिता च स्वयं माया सा खलु बुद्धितत्त्वम् असृजद्योऽसौ महानुच्यते तत्रासौ त्रिगुणात्मकोऽपि च महान् सत्त्वप्रधानः स्वयं जीवेऽस्मिन् खलु निर्विकल्पमहमित् युद्बोधनिष्पादकः चक्रेऽस्मिन् सविकल्पबोधकमहं तत्त्वं महान् कल्वसौ सम्पुष्टं त्रिगुणैस्तमोति बहुलं विष्णो भवत्प्रेरणात् सोऽहं च त्रिगुणक्रमात् त्रिविधतामासाद्य वैकारिको सोऽहं च त्रिगुणक्रमात् त्रिविधतामासाद्य वैकारिको भूयस्यै जनतामसाविते भवन् नाद्येन सत्त्वात्मना देवानिन्द्रियमानिनो कृतदिशा वातार्कपास्यस्विनो वह्नीन्द्राच्युतमित्रकान् विदुविधि श्रीरुद्रशारीरकान् भूमन्मानसबुद्ध्यहङ्कृतिमिलत् चित्ताख्यवृत्त्यन्वितं तच्चान्तःकरणं विभो तव बलात् सत्त्वांस एवासृजत् जातस्तैजसतो दशेन्द्रियगणः सत्तामसा सांस्यात् पुनः तन्मात्रं नभसो मरुत्पुरपते शब्दो जनित्वद्बलात् शब्दाद्व्योम ततः ससज्जिदः विभो स्पर्शं ततो मारुतं तस्माद्रूपमतो महोत चरसं तोयं च गन्धं महीम् एवं माधव पूर्वकलनात् आद्याद्यधर्मान्वितं भूतग्राममिमं त्वमेव भगवन् प्राकाशयस्तामसात् एते भूतगणास्तदेन्द्रियगणा देवाच्च जातः पृथक् नोऽसे कुर्भुवनाण्डनिर्मितविधौ देवैरमीभिस्तदा त्वं नानाविधसूक्तिभिर्नुतगुणा सत्त्वान्यमून्या विसन् चेष्टाशक्तिमुदीर्यतानि घटयन् हैरण्यमण्डं व्यताः अंडं तत्खलु पूर्वसृष्टसलिले तिष्ठः सहस्रं समाः निर्बन्धन्न कृता चतुर्दश जगद्रूपं विराडा वयं साहस्रैकरपादमूर्धनिवहैर्निःशेषजीवात्मको निर्बातोऽसि मरुत्पुराधिपसमां युत्रायस्व सर्वामयात्।